कीर्ति अंगस्य व्यजनिसुत सवेन नामा यद्दोष व्यधितमति सराजवर्य त्वत्पादे निहितमना ध्रुवकुलेव तुङ्गद कीर्ते अङ्गस्य व्यजनिसुत सवेन नामा यद्दोष व्यधितमति सराजवर्य त्वत्पादे निहितमना क्षितितलपालनाय वेनः पौराद्यैरुपनिहित कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययम् न्यरौ क्षितितलपालनाय वेनः पौराद्यैरुपनिहित कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययम् न्यरोऽसीत् कथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशाम् अनायिवेनः खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परिमधितात् अथो रुदण्डाद् दोदण्डे परिमधिते त्वम् आविरासि खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परिमधितात् अथो रुदण्डाद् दोदण्डे परिमधिते त्वम् आविरासि पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदम् धरित्रीम् आक्रान्ताम् निजधनुषा समा अकाशी पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या
कबलित संबदं धरित्री आक्रांतं निज धनुषा समा अकाशी भूयस्तं निज कुल मुख्य वल्सयुक्तै समुचित चारु भाजनेषु अन्नारिण्यभिलषितानि तानि तानि स्वच्छन्दं सुरभितनुं पदोदुहस्वं भूयस्तां निजकुलमुख्य वल्सयुक्तैः देवाद्यै समुचित चारु भाजनेषु अन्नारिण्यभिलषितानि तानि तानि स्वच्छन्दं सुरभितनुं पदोदुहस्त्वम् मघ्रीस्त्वयि त्रिधामन् आरब्धे शततमवाजिवेधयागे स्पर्धालु शतमघ एत्यनीजवेषु हृत्वाश्वं तव तनयात् पराजित अभूत् मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषं रुन्धानि कमलभवि क्रतोः समाप्तौ साक्षात्त्वं मधुरिपुमैक्षधाः स्वयं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषं रुन्धानि कमलभवि क्रतोः समाप्तौ साक्षात्त्वं मधुरिपुमैक्षधाः स्वयं स्वम् उपलभ्य भक्तिमेका गङ्गान्ते विहितपद कदापि देवत् सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठा सनकमुखान् मुनिपुरस्ता विहितपद कदापि देवत् सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठा सनकमुखान् मुनिपुरस्ता